संन्याससूत्रं प्रारभ्यताम्। ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजते तद्धतयो विशन्ति वेदान्तवेज्ञानसुनिश्चितार्थात् संन्यासयोगः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुञ्चन्ति सर्वे दहरं विपापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसगस्तं तत्राभिदहरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदाढ्यो स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिर्लीनस्य यः परस्य महेश्वरः। ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।